ओम श्री गुरुभ्यो नमः। हरि ओम। अयं मधुमदतमः स्तः सोमहार्थवृधा तम अशिना पिबतं तिरः अन्यं दत्तं रत्नानि दाशिषे त्रिवन्धुरेण त्रिवृता स्वपेशा सार्थेन आयातम् अशिना कण्वासः वां ब्रह्मा कृण्वन्ति अध्वरे तेषां हि शृणुतं हवम् अश्विनामधुमदत्तं पातं सोमृतवृधा अथ अद्य दस्रा वसो बिभ्रातार्थे दाश्वांसम् उपगच्छतम् त्रिसदस्थे भरीषि विश्ववेदसा मध्वा यज्ञं मिमिक्षितम् कण्वासः वांस्त सोमाः अभिद्यावः युवा ममन्ते अशिना याभिः कन्नम् अभिष्टिभिः प्र आवातं एवम् अशिना ताभिः सो अस्मान् अवतं शुभापति इति सुदासे पृक्षाः वहतम् अशिना रयिं समुद्रात् उत वा दिवः परि अस्मीति दत्तं पुरस्पृहं यत् नासत्या परावति यत् वास्तः अधितुर्वशे अतः अर्थेन सुव्रता नः आगतं साकं सूर्यस्य रश्मिभिः अर्वाञ्चा वां सप्तायः ध्वरश्रियः वहन्तो सवाना इति उप इषं पृञ्चन्ता सुकृते सुदानावे बर्हिः सीदतं नरा तेन नासत्या आगतं रथेन सूर्यत्वचा येन शश्वात् ऊहतो दाशिषे वसो मध्वः सोमस्य पीतये उक्तेभिः अर्वाकावासे पूर्वसो इति पूर्वसो अर्कैः च निहयामहे शश्वात् कण्वानां सदासि प्रियैः कं स्वं बभुथोः अशिना सह वामेन नः उषः वि उच्चदुहितः दिवः सह जिम्नेन बृहता विभावरीराया देवी दास्वाति अश्वावतीः गोमातिः सुविदाः भूरि च वन्दावस्तावे उत ईर्य प्रतिमा सुनृताः उषः चोद राधाः मघोनाम् उवास उषाः उच्चात् च नु देवी जीराहार्थानां ये अस्याः आचरणेषु दध्रे समुद्रेण शर्वस्यवाः उषाः ये ते प्रायामेषु इञ्जते मनः दानाय सूर्याः अत्र तत् कण्वः येषां कण्वतमः नाम गृह्णाति नृणाम् आघयषा इव सुन्दरी उषाः याति प्रभुञ्जति जरीन्दी वृजानं पतवती ईते उत्पातयति पक्षिणाः वीया सृजति समानं वि अर्थिनः पदं न वेति ओदाति वयाः नकीः ते वांसाः आस्ते वि उष्टो वाजिनीवती एषा युक्ता परावतः सूर्यस्य उद अयानात् अधिष्टमर्थेभिः सुभगा उषाः इयं वि याति अभिमानोषान् विश्वं अस्याः नाम चक्षासे जगात् ज्योतिः कृणोति सुन्दरी अपद्वेषः गृह्णते मुघोनी उषाः उच्यते अपद्वेषः गृह्णते मुघोनी उषाः उच्यते गृह्णते मुघोनी अपद्वेषः मुघोनी उषाः उच्यते अपसृताः उष दुहिता दिवः उषा उच्यते अपसृताः उषाः आयाहि भानुना चन्द्रेण दुहितः दिवः आवहन्ति भूरि अस्मभ्यं सौभागं उच्छन्ति द्विष्टिषो विश्वस्य हि प्राणानं जीवानं ते इति वीयते उच्यसे सुन्दरी सा नहार्थेन बृहदा भावरे श्रुति चित्रमुखेऽहम् उषाः वाचं हि वंसायः चित्रः मानुषे जने तेन आवह सुकृतः धुरानुपाये त्वा गृह्णन्ति वन्नायः विश्वान् देवान् आवह सोमापिति अन्तरिक्षात् उषः त्वं सा अस्मासु धाः गोमाता श्ववदुक्थ्यं उषाः वाचं सुवीर्यं यस्याः उष्णन्तः अर्चयः प्रतिभद्राः दृक्षित सा नहारिं श्ववारं सुपेशासं उषाः ददातु सुग्यं ये च देहि त्वां ऋषायः पूर्वे उते धूरे अवासे महि सा नहास्त्वमान् अभिगृह्य रथा सा उषाः शुक्रेण श्रुतिषा उषाः यद् अद्य भावनाविद्वारो ऊर्णवः दिवः प्रनहाच्छदात् वृकं वृथो चर्धिः प्रदिवि गोमातिः ईशाः सं नहाराया बृहता विश्वपेश सा मीक्षा संविषाभिः सं जिम्नेन विश्वतुरा उषः महि संवाजिः वाजिनीवती उषाः भद्रभिः आगहि दिवः सुते रोचनात् अधि वहन्तो अर्णप्सावः उपत्वा स्वामिनः गृहं सोपेशासं सुखं रथं यम् अधि अस्ताः उषः त्वं तेन सुश्रवासं जनं प्रवद्य दुहितः दिवः वयाः चिरते पतितृणाः द्विपदचतुः पद अर्जुनी उषाः प्रारण्यर्तो न दिवः अन्तेभ्यः परि वि उच्छन्तीः रश्मिभिः विश्वं भासि रोचनं तां त्वां उषः वसु यवाः गेहिभिः कण्वाः अनुष्ठ
उत ओङ्तीत्यं जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यम् अपात्ये तायवः यथा नक्षत्रायन्ति अक्तुभिः सूराय विश्वचक्षसे अदृश्यम् अस्य केतवः वीरश्म्यः जनान् अनो भ्रजन्तः अग्न्यः यथा तरणिः विश्वदर्शनः ज्योतिः कृत असि सूर्य विश्वम् आभासि रोचनं प्रत्यं देवानां विशाः प्रत्यं उदयेषि मानुषान् प्रत्यं विश्वं स्वाहा दृशे येन पावकचक्षसा भृण्यन्तं जनान् अनो त्वं वरुण पश्यासि विद्यामिषीर्दाः पृथुः आमिमानः उक्तभिः पश्यन् जन्मानि सूर्य सप्त त्वा हरिताः अर्थ एव हन्ति देव सूर्य श्रुतिः केशं विचक्षण अयुक्ता सप्त शुण्डिवः शूरः अर्थस्य नप्त्याः ताभिः अतिसुयुक्तिभिः उत वयं तमासः परि ज्योतिः पश्यन्तः उत तारं देवं देवत्रा सूर्यम् अगन्म ज्योतिः उत्तम उत यन्न अद्य मित्रं महा आरोहन् उत तारां दिवं रोगं मम सूर्य हरिमानं च नाशय शुकेशो मे हरिमानं रोपणाकासो दधिंसि अथो इति हरद्रवेशो मे हरिमानं निदधिंसि उत अगात् अयम् आदित्यः विश्वेन सह तुषिन्तं मह्यं रन्धेन्नमो इति अहं दुषितेऽर्धम् अभीत्यं मेषं होतं ऋग्म्यम् इन्द्रं गेहेभ्ये मदतः स्वाहार्णवं यस्य द्यावाहना विचरन्ति मानुषा भुजे मम्मिष्टम् अभे विप्रं वर्चत अभींसु अभिष्टिं मोदयाः अन्तरिक्षा प्रान्तवेशिभिः आवृतम् अभींसु अभिष्टिं मोतयाः अन्तरिक्षा प्रान्तवेशिभिः आवृतम् इन्द्रं दक्षा सहार अभींसु अभिष्टिं मोतयाः अवन्वन् अभीमवन्सु अभिष्टिं मोतयाः अन्तरिक्षा प्रान्तवेशिभिः आवृतम् इन्द्रं दक्षा सहार भवाः मदचिरं शुतक्रातुं जवानी सुन्दरता आहृत त्वं गोत्रमङ्गीर्हाभ्यः वृणोत अपाहुत अत्राय शतदूरेषु गातुवित् ससेनाचिदेवि मदाया वहा वसु आजो अद्रिं वसानस्य नर्तिन् त्वम् अपां विधाना वृणोः अपाधार्यः पर्वाते दानो मदवसो वर्त्रं यत् इन्द्रशवासावादीः अहिमात् इति सूरीं दिवि अरोयः दृशे त्वं मायाभिः अपामायिनाः धमः शुद्धाभिः ये अधिषुप्तो अजुह्वत त्वं विप्रोः नृम्णः प्रारुचः पुरः प्रारजिष्वानं तस्य हत्येषु अविथ त्वं कुत्सं विष्णु हत्येषु अविथारन्ध्याधिथे ग्वाय शम्बारं महान्तं उचित अर्बुदं नीकृमिः पदासनात् एव तस्य हत्याय जिघ्निषे ते इति विश्वादिवीषि सिद्ध्यगृहिता तव राधाः सोंपिताय हर्षे तव वज्रः जिग्धे बाह्वोः इतः वृष्ट्या शत्रोः अधा विश्वानि वृष्ण्या अवा विश्वानि वृष्ण्या बीजानीहि आर्यान् ये च तस्यावः परिष्मादेरन्ध्य शासात् वृतान् शाकी भवजामानस्य चोदिता विश्वा इते ताते धम्मादेषु चकन अनुव्रताय रन्धिन्नपव्रतान् भूभिः इन्द्राश्न्धेन्ननाभवः वृद्धस्य चिदवृद्ध्यातः जामिनक्षतः स्तवानः वम्रः वीजघानः सन्ध्याः तक्षात् ते उष्णा सह सासः वीरोदासीति मज्मना बाधते शवः आत्वावातस्य निर्मणः मनः युजाः आपूर्यमानम् अवन् अभिश्रवः मन्दिष्ट इति उष्णे काव्यश्च इन्द्रः पङ्कु इति पङ्कुत्तराभितिष्ठति उग्रः इम्निः अपः स्रोतः सा सृजते विष्णुस्य द्रमिताः ईरते पुरः आस्मार्थं पानेषु तिष्ठसि शार्यतस्य प्रभृताः एषु मन्दसे इन्द्र यथा सोमेषु चाकनाः निर्वाणं श्लोकम् आरोहसे दिवि अदाताः अर्भां महते वचस्य वे क्षीवाते वृचयामिन्द्र सुन्वदे मेना भवा वृष्णस्य शुक्रतो इति सुकृतो सवानेषु प्रवाच्या इन्द्राः श्रायिषु द्याः निरेगे वज्रेषु स्तोमाः दुर्याः नायुपाः अश्वयोः कव्योः रथयोः वसुयोः इन्द्रः इति रायः क्षयति प्र इन्द्र इदं नमः शुभाय स्वराजयश्माय तवसे वाचि अस्मिन् इन्द्रव्रजे सर्ववीराः स्मृत सूरिभिः तव शर्मन् स्यम त्यं स्वमेषं महे स्वाविदं विष्णुं यस्य शुभाः साकं ईरते अत्यं न वादं ममन शिरं रथं वा इन्द्रं वृत्यामवासे सुकृतिभिः सह पर्वतः न धरणेश अच्युतः सहस्रम् उदितविश्ववृधे इन्द्रः इति वृत्रमवाधीत व्रतम् उपजन् अर्णां से दर्शनान्धसा सहाहि द्वरः द्वरिषु वव्रः उधानि चन्द्रबुद्धनामद वृद्धामनिषिभिः इन्द्रं तम् अह्वेषु अपस्याध्यामिष्ट रातिं सहाहि पप्रियन्दसः आयं प्रणन्ति दिवि सद्मपरिषः समुद्रं न सुब्भाः स्वाहाभिष्टायः तं वृत्रहत्ये अनुतस्थूत्याश्माः इन्द्रमवादाः हुरतप्सवः
अभि स्ववृष्टिं मदे स्यद्यतः ऋग्भिः एव प्रविणे स्रुहोतियः इन्द्रः यत् वज्री दृश्यमानः अन्धासा भिनते वलस्य प्रधीन एव तृतः परीं घ्नाचरतीत्विशेषवः अपः वृत्तिरदासा बुद्धिम् आशीत् वृत्तस्य यत् प्रवणेधो गृभिषणानि दिगन्तान्वोः इन्द्रातन्युतं हृतं न हि त्वानि ऋषन्ति उर्म्याः ब्रह्माणि इन्द्र तव यानि वर्धाना त्वष्टा आचरते ऐद्यं वृधे एषवः त्वक्षावतिर्मभिभूति ओतसं दघन्वानुमोङ्गति हरिभिः सम्भृतकरोति सम्भृतकृतो इन्द्रवृत्रमनुषे गातो इन्नपः ऐच्छथाः बाह्वोः वज्रम् आयुसमुधार्यः दिवि आसूर्यं दृशे बृहत् स्वचन्द्रमावतयत् उक्तिम् अकृन्वत भेसारोहाणं दिवः यत् मानुषप्रधनाः इन्द्रं मूर्तयः स्वाहा नृसाचा मृतः मादन् अनो द्यौः श्याम अवानहेः स्वनातयो अवीत् भीषा वज्रः इन्द्रते वृत्रस्य एत बद्विधानस्य रोदसी इति मते तस्य शवासाभिनत शिराः यत् इत नो इन्द्र पृथ्वीदश बुधिः अहानि विश्वातन्दकृष्ट्यः अत्र अहाते मघवन्नविश्रुतं साः जामनो शवासा बर्हणा अभूत् त्वम् अस्य पारेरदासः वि ओमनःसभूति ओदाः अवासे दृष्टिमनः चकृषे भूमिं प्रतिमानं ओजसः अपः स्वार्धि स्वाहा भूः येषि आदिवं त्वं भुवः प्रतिमानं पृथिव्यार्षवीरस्य बृहतः पतिः भूः विश्वं मा अपराः अन्तरिक्षं हि तद्मध्यानिकी अन्यः त्वा वा अनु न यस्य जवा पृथ्वीति अनुवचः न सिन्धवरसः अन्तं मानुषो न उत स्ववृष्टिं मदे यस्य उद्यतः एकः अन्यत् चकृषे विश्वं मानुषिक आर्चन् अत्र मृतः अस्मिन् अजो विश्वे देवसाः मदन् अनु त्वा वृत्रस्य वृष्टिमदा वधेनानि त्वम् इन्द्र प्रति आनं जघन्थ नि ऊङ्ति सुवाचं परामहे भरामहे गिराः इन्द्र आयसदाने विश्वातः नोचित हि रत्नं सताम् एवावीतत् न दुः स्तुतिः द्रविणा देशो शिष्यते सताम् एव अवीतत् न दुः स्तुतिः द्रविणः देशो शिष्यते दुरः अश्वस्य दुरः इन्द्रगोः असि दुरः इवस्य वसुनः इनापतिः शक्षा नरः प्रदिवः कामकर्षणासखास्खिभ्यातम् इदं ग्रींसि श्ची वः इन्द्र पुरुकृतजिमुत तमा तव इदम् अभितः चकिते एवसो अतः संगृभ्यः विभूते आभरमा यतः चरितुः कां मुनिः एभिः जुभिः सोमनाः एभिः इन्दुभिः निरुन्धनः मातुं गोभिः अश्विनाः इन्द्रेण दशुन्दरेन्दः इन्दुभिः तद्देशसासं विशारभिमिः सम इन्द्राराय सम विशारभिमिः संवाचैः चन्द्रैः भिद्युभिः सम देव्या प्रमत्याभिर शुष्म्या गो अग्र्याश्वत्यारभिमिः ते त्वामदाः धन्यतानि वृष्ण्या ते सोमासः हत्येषु स्तुपते यत् कार्वे दशा वृत्राणि अप्रति भरिष्मतेनि सहस्राणि बरेयः युधा इदम् अभाग यद् शीदृष्णो या पुरापुरं सम इदं हंसि ओदसा नम्याः यत् इन्द्र सख्या परावतीनि बरेयः नमोचिं नाम मायिनं त्वं करञ्जम् उदा पर्णीं मुदीः तेदिष्ठ्याधिते वस्य वर्तनी त्वं शदामङ्गृतस्याभिनत् पुरानुदः परिसुता ऋजिशाना त्वम् एतानजन राज्ञाः द्विदशामन्थनासु श्रवासा उपादिग्मुषाः षष्टिं सहस्रा नवतिं नवाश्रितानि चक्रेणर्थ्याधोपदावृणक् त्वम् अविथासु श्रवासं तवा उदिभिः तव त्रमाभिः इन्द्रातोर्वायनं त्वम् अस्मै कुत्सम् अतिथे gwam आयुं महे राज्ञे युनेरन्धनायः ये उत ऋचि इन्द्रदेव गोपाः सखायः ते शिवतामाः साम त्वां स्तोषमा त्वया वीराः द्राघीयः आयुः प्रतरं दधानाः मानः अस्मिन्नमुखवन्नः पृथो सोमसि निहिते अन्तः शवसापरिनशे अक्रन्दयः नद्यः रोरुवदवना कथा न क्षुनिः भीसासम् अर्थ अर्चशक्राय शाकिनेश्चि वदे शृण्वन्तम् इन्द्रं महीन्नाभिस्तुः या तृष्णा शवासा रोदासि इति उभेति वृषार्षभाः निरञ्जिते अर्चा दिवे बृहते सुष्यं वचः स्वक्षत्रं यस्य दृषदमनः बृहदश्रावाः सूरः बर्हणः कृतः पुरः हरिभ्यां वृषभार्थाः हि सः त्वं दिवा बृहतः सानोकपिः वा त्वना दृषदा शम्बारम्भत् यत् मायिनाः वृन्दिनः मन्दिनाः दृषदशिदां गभस्तिम् अशनिं प्रतिन्यसि नि यत् वृणक्षेषस्य मूर्धनि शुष्णस्य चित् वृन्दिनः रोरुवदवनाः प्राचीनेन मनसा बर्हणा वता यत् अद्य कृण्वः कः त्वापरि त्वम् आविथा नर्यं त्वर्वशम् इदं त्वं तुर्वीतिं वयं शक्रतोदिशकृतो त्वं रथम् एताशं कृत्वे धने त्वं पुरः नवतिं दम्भ्या नव सः राजास्तपदे शुशुवत् जनाः रातहव्यः प्रतीयः शासं मिन्वाति उक्था वा यः अभिघ्नाति राधा सा दानुः अस्मि उपारापनुते यदिवः
असां क्षत्रमसामा मनीषा प्रासमप्पाः पासा सुन्दोने मे ये ते इन्द्र ददृशा वर्धेन्द्रियमहि क्षत्रं स्थवीरं विष्णुं च तुभ्या एते बहुलाः दुग्धाः तमोसदाः तमसाः इन्द्रापानाः वि अश्निः तर्पया कामं येषाम् अथ मनाः वसुदयाय कृष्व अपामतिष्ठते धरन् अह्वरं तमाः अन्धः वृत्रस्य दशरेषु पर्वतः अभीं नद्यः वृणायताः विश्वाः नुष्टाः प्रवनेषु अभीं नद्यः वृणायताः विश्वाः नुष्टाः प्रवनेषु जघ्निते सह वृद्धमधीधाः जुम्नम् अभीन्द्रः अन्ध्यः विनाहिताः विश्वाः नुस्ताः प्रवनेषु जघ्निते सह वृद्धम् अधीधाः जुम्नम् अस्मै धीमहि क्षत्रं जनाषाढ इन्द्रादव्यं रक्षा च नः मुघोनाः पाहि सूरीनराये च नः सो अपत्येषेधाः दिवः च तस्य वरिमावि पृथेन्द्रं न पृथिवी च न प्रति भीमः द्विष्मान् चर्षणिभ्यः आतपः शीदेवतं तेजसे नांसकः सह अर्णवः नाड्यः समुद्र्यः प्रति गर्भणादि श्रीदावरीमभिः इन्द्रः सोमस्य पिते इति सनात् सा युध्मावदासा वनिष्ठे तम् इन्द्रपर्वतं न भवदासे महानन्नस्य धर्माणां विरजिसि प्रावीर्येण देवता आदित्यगिते विशस्मे विग्रह कर्माणि पुराहितः सहायते वनेन सुभ्यवतश्रे चारोजनेषु प्रब्रुवाणः इन्द्रियं वृषा छन्दो भवति हरितः वृषा क्षेमेन धैनां मघवात् इन्वति सहायते महानि संविधानि मधुना आक्नोति धुमावधा साजनेभ्यः अथ च न शरदधति तुषि मते इन्द्राय वज्रं घनिघ्नते उतं सहा हि श्रवस्यो सदानानि कृत्रिमाक्ष्म्या वृधानावधा सा विनाशेन्न ज्योतिंषे कृन्वन्न वृकाणि यज्ञाव्यव सुकृतो सर्तव्यापाश्रित दानाय मनाः सोमपवन्नो अस्तु ते अर्वाञ्चा हरिदेवश्च आकृति इमिष्ठा सा साराथया ये इन्द्र तेन त्वाहेताः आदभ्रन्ति भूर्णायः अप्रक्षितमसो भृश्यस्तायोः शाल्ंसः तन्वीश्रुतः दधे आवृतसा अवतसा न कर्तृभिः तनुषु ते कृतावः इन्द्र भूरायः एषः प्रपूर्वी अवतस्य तमृषः अत्यः नायोषामुत इंस्तभ्रुवनिः दक्षं महे पायते एरण्यं रथम् आवृत्य हरियोगं प्रभासं तं घूर्त्याः निमिषा परीनसा समुद्रं न संचराने सनिशिवाः पतिं दक्षस्य दत्तस्य नोसः गिरिं न वेनाः धीरोः तेजसा सह तुर्वणिः महानारेणोपुंसे गिरेः वृष्टिः न भ्रस्ते तुजाशवः येन विष्णुम् आयनम् आयसहं देद्रः आभूषो रमयते निदामानि देवी यदि तविषि त्वावृधा उते इन्द्रं सशक्ति औषधं न सूर्याः बाधाते तमः ईर्तिरनुबृहतर्हि सुनिः वीयतराधर्णं मचूतमृतः अतस्तिभा दिवः अथ आसो बर्हणा स्वाहा मीळ्हे मदे इन्द्रहर्ष्याहन्नवृत्रं नि अपां जहार्णवं त्वं दिवः धर्णं दिशे वदसा पृथिव्याः इन्द्रः सदानेषु माहिनः त्वं सदस्य मदेर्न धर्णं दिशे वदसा पृथिव्याः इन्द्रः सदानेषु माहिनः त्वं सदस्य मदेर्नः अपः विवृत्रस्य समया पाश्यार्जः प्रामिष्टाय बृहदे बृहदरायस्तेष्माय तपसे मतिम्भरे अपाम् एव प्रवणे स्याधोदरं राधाः विश्व आयुषवासे अपाव्रतम् अधा ते विश्वं मनोः सदेष्टे आपाः निम्ना एव सवाना विष्मातः यत् पर्वते न सम्मशीतः हरितः इन्द्रस्य वज्राः अश्निधीता हिरण्याः अस्मै भीमाय नमः दासम् उद्धरे उषाः न शुभ्रेया भरपणीयस्य यस्य धाम शर्वासे नाम इन्द्रिं ज्योतिः अकार्य हरितः न अयासे मे ते इन्द्र ते वयं स्तुतये त्वा आरभ्यतरांसे प्रभुवसोति प्रभुवसो निहितुत अन्यः गिरुणः गिरः सघत क्षोणिः इव प्रतीनः हरियतद्वचः भूरि ते इन्द्र वीर्यं तव स्मसि यस्य ततोमुखवन्यकामाप्रण अनु तेजोः बृहति वीर्यं ममेयं च ते पृथिवी निमे वदसे महामुर्मज्रेण वज्रेण परवशः तकृत्थ अव असृजहान वृताः सर्तवी अपास्त्राविषं दिदिशे केवलं सः नोचित सह जामृतः नीतुन्ते होता आयुध दूतः भवत विश्वासः विसाधिष्ठेभिर्दः मे आदेवतादाविषावास्ति आसुमद्मयमानः जरः त्रिषु अतिशिन्न दशेषु तिष्ठति अत्यः न पृष्ठं पृष्ठस्य रोचते दिवः न सानोस्तनीन्न चिकृत क्राणा रुद्रेभिः वसुभिः बृहहितः होतानि सत्तः ऋषाडमृत्यः अर्थः वसुभिः पुराहितः होतानि सत्तः ऋषाडमृत्यः अर्थः न विक्षोर्निशानः आयुषो वि आनुषुगवार्या देवः ऋन्वति
विपात जुतः दशेषु तिष्ठते वृथा दुःभिः सर्ण्यात् शनि त्रिषु यदग्ने वन्ना वृष इति कृशं ते मार्षात् ऊर्मे जर तपोतिं भावने आवाद चोदितः यूथेन सह्वानभावतिं सगः अभिव्रजन्नाक्षितं पादसारथः स्थातो चर्थं भयते पतित्रिणः तदुः त्वाभृगावः मनुष्येषु आरीं न चारं सोऽहं जनेभ्यः होतारमग्ने अतिथिम्बरेण्यं मित्रं न शेवं दिव्याय जन्माने होतारं सप्तजुह्वाः यदिष्टं यं मघतः वृन्ते धुरेषु अग्निं विश्वेषां रतिं वसो नाम सप्रियामि प्रयासायामि रत्नम् अच्छिद्रा सुनो इति सहसः नः अद्य स्तुर्भ्यः मित्रमः शर्म यच्छ अग्ने ग्रन्थम् अम्मा सह वृष्या ऊर्जाः नपात पुहुभिः आयासभिः भवावरोधं गृणते भावः भवा मघवाद्भ्यः शर्म मघवाद्भ्यः शर्म ऋष्या नः अग्ने अम्मा सह ग्रन्थं प्रातः मुक्षुधिया वासो जिज्ञात् वयाः यदग्ने अग्न्याः ते अन्ये त्वे इति विश्वेऽमृताः मादयन्ते वैश्वानरनाभिः असि क्षितिनां स्तोना इव जनान् उपमितयन्थ मूर्धा निवानाभिः अग्निः पृथिव्याः अथ भवत रतिः रोदस्योः तं त्वादेवसा जनिन्द देवं वैश्वानर ज्योतिः आर्याय आसूर्ये न रश्म्याः ध्रुवसाः वैश्वानरे धरे अग्नावसूनि यः पर्वतेषु वशादिषु अपुसो या मानुषेषु असि तस्य राजा बृहति वेदि बृहति इव सुनिवे गिरः होता मनुष्याः न दक्षाः स्वाहावतेस्त्युष्माय पूर्वीः वैश्वनराय नरतामाय इह्वीः इव सुनिवे गिरः होता मनुष्याः न दक्षाः स्वाहावते इव सुनिवे गिरः होता बृहति वेदि बृहति इव सुनवे गिरः होता बृहति इव सुनवे दिवा होता वेदि बृहति इव सुनवे दिवा होता मनुष्यः न दक्षाः बृहति वेदि बृहति इव सुनवे रोदसीति गिरः होता मनुष्यः न दक्षाः स्वाहावतेस्त्युष्माय पूर्वीः वैश्वानराय नरतामाय इह्वीः दिवः चिरते बृहतः दातवेदः वैश्वानर प्रारिचे महितं राधा कृष्टीनामसि मानुषीणां युधा देवेभ्यः वरीवहात् कृतः प्राणो महित्वं ऋषभस्य वचं यं पूर्वः वृत्रहणं सचन्ते वैश्वानरः दस्युः अग्निः जघन्वान् अधोनोदकाष्ठाः अवाशं दस्युम् अग्निः जघन्वान् अधोनोदकाष्ठाः अवाशम्बारम्भेत् वैश्वानरः महिम्ना विश्वकृष्टे भरद्वादेषु अजितः वा शातवनेयेषनेभिः अग्निः पुरोनीते जरते सुनृतावान् वह्निं यशसं विदधस्य गजं सप्राव्यं दोतं सद्या अर्थं जन्मान् म्रीं एव प्रशस्तं रातिं भरते भृगावे मादर्शा अस्य शसोऽभ्यासा सन्ते हविष्मन्दा उषिजाः ये च अमृताः दिवाचरे होतानि असदि होता आपृच्छ्या विष्पति न्यास दिवाचरे दिवाचरे पूर्वाहानि असदि होता आपृच्छ्याः विष्पति विक्षो वेदाः तं नव्यासि हृदः आजायामानम् अस्मत् कीर्तिं मधु तिक्वमस्याः यं मृत्युजाः वृजने मानुषसा प्रैसुन्दः एव अजिजान्त उषिक पावकः वसुः मानुषेषु वरेण्यः होतानि अधायि विक्षो दमो नाः गृहपातिदमे आग्निः भूतरिपतिरीणां तं त्वा वैं पतिम् अग्निरीणां प्राशंसामहामतिभिः गोतामसा आशुं न वादम्बरं मर्दिन्दः अस्मै इति उङ्क्ति प्रातवसे तुराय प्रियः न हर्मि त्वं माहिनाय ऋचिशमाय ध्रिकवेऽहम् इन्द्राय ब्रह्माणि रथतमा प्रियः इव प्रायंसि भ्रामि आङ्गुषं बाधेषु वृक्ति इन्द्राय हृदा मनसा मनीषा प्रत्नाय पत्ये धियः मृदिन्त त्यमुपमं साम्भ्रामि आङ्गुषम् आस्येन मम्मिष्टम् अच्छोक्तिभिः मदीनां सुक्तिभिः सूर्यं वृद्धिः स्त्वं संविनोमि रथं न तष्टा इव तद् सेनाय गिराः च गिर्वाहसेषु वृक्ति इन्द्राय विश्वम् इन्नं मेध असेषु वृक्ति इन्द्राय विश्वम् इन्नं मेधीराय सप्तमीम् इव शिवस्य इन्द्राय अर्कं जिह्वा सम्बन्ध्ये वीरं दान ओकसं वन्दिद्धि पुरां घोर्तश्रावसं धर्मानं त्वष्टा दक्षिणवज्रं सभातं स्वरीम्रणाय वृत्रस्य चिरवदत् येन मर्म तुजन ईशानः तुजा केधाः अस्य यद् उङ्क्ति माधो सवानेषु महापितुं भविवानचारो अना इति उङ्क्ति माधो सवानेषु सद्यः महापितुं भविवानचारो अना मुषायद विष्णुः पतितं श्रीयानविद्यादवराहं तिरः द्रिमस्ता
गणाः चिरे देवपत्नीः इन्द्राय अर्कं हयते वृत्यो भो परे द्यावा पृथ्वीति जभ्रे उर्वीति न अस्याते इति महिमानं परिस्थ इति स्तः अस्या इत् प्रारचये महितं दिवः अस्या इत् एव प्रारचये महितं दिवः पृथिव्याः परि अन्तरिक्षात् स्वराडिन्द्रः दमे आविश्वगोर्तः स्वरिः अमुत्रा वक्षेरणाय शवासाशिन्तं विवर्षिते वृत्रमिन्द्रः गाः न शिशन्तं विवर्षिते वृत्रमिन्द्रः शवासाशिन्तं विवर्षिते वृत्रम् शवासाशिन्तं वज्रेण वृत्रमिन्द्रः शवासाशिन्तं विवर्षिते वज्रेण वृत्रमिन्द्रः गणाः न व्राणाः गाः न व्राणाः अमुनीः अमुञ्चते अभिश्रवः दावने सचेताः गाः न व्राणाः अवनीः अमुञ्चते अभिश्रवः दावने सचेताः त्वेषसारन्तः सिन्धवः परीयते वज्रेण सीमयिच्छत् ईशानकृते दाशिषेद शसिन् तुर्विताय गातुं तुर्वनिः करितिकः भरतु तु जनः वृत्राय वज्रम् ईशानः केधाः गोः न पर्वाविरत तिरश्चाशिन्नर्नांसि अपां चर्धिः प्रब्रूहि पूर्व्यानि तुरस्य कर्माणि नव्या उक्तैः उधे यद् स्नानः आयुधानि निर्घायमानः निरणादि उधे यद् स्नानः आयुधानि निर्घायमानः निरणादि शत्रून् शवासाशिन्तं विवर्षते अभिया गिर्याः च दृढाः द्यावाः च भूमः धनुषाः तुजेति इति उपो इति वेनस्य जोगुवानः वनिं सद्यः भूते वीर्याय नोधाः तद् अनोधाय येषाम् एकः यद् वह्निभुरेः ईशानः प्राएताशं सूर्ये पुस्पृधां सविश्वेस्मिन् अवते इन्द्रः एव ते इन्द्र हरियोजना सुवृत्ति इन्द्र योजना सुवृत्ति एव ते हरियोजना सुवृत्ति इन्द्र ब्रह्माणि गोतामसा कृन् आयुषो विश्वपेशं धिं दाः प्रमन्मे हरि ओम।